वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरस्थ पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत विभागे आचार्यः अस्मि। अद्य शे निपात एकाजनांग इति द्वे सूत्रे अधिकृत्य अध्यापयामि। अस्मिन् पाठ्यांशे ये मुख्याः अंशाः वर्तन्ते ते संक्षेपतः मया उच्यन्ते। शे इति सूत्रस्य सामान्यतः अर्थवर्णनं क्रियते। शे इति एदन्तः निपातः प्रगृह्यः स्यादिति। अस्मे इन्द्रा बृहस्पति इति उदाहरणमपि विव्रियते। एवं काशे कुशे वंशे इत्यादौ शे इति शब्दस्य दर्शनात् प्रगृह्य संज्ञापत्तिः उच्यते। अर्धवद्ग्रहणे नानर्थकस्य इति परिभाषया प्रगृह्य संज्ञापत्तिः नास्ति इति विव्रियते। एवमपि हरिषे बभ्रुषे इत्यादौ प्रगृह्य संज्ञापत्तिः प्रदर्श्यते। तत्र शे इत्यस्य अर्धवत्वमेव वर्तते। अतः अर्थवद्ग्रहणपरिभाषया वारणं कर्तुं नैव शक्यते इत्युच्यते। तथापि लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया तत्र प्रगृह्य संज्ञा वार्यते। हरिषे बभृषे इत्यादौ शे इत्यस्य लाक्षणिकत्वात् तस्य ग्रहणं नास्ति इति प्रदर्श्यते। अनन्तरं निपात एकाजनाङ् इति सूत्रस्य अर्थवर्णनं क्रियते। आङ् भिन्नः एकाच् अर्थात् अज्रूपः यः निपातः सः प्रगृह्यः स्यादिति सिद्धान्तकौमुदीरीत्या भवतां सौकर्याय प्रथमतः अर्थवर्णनं क्रियते। अनन्तरं महाभाष्योक्तरीत्या निपातपदसार्थक्यम् उच्यते चकारात्र जहारात्र इति। अनन्तरं एकाच् पदाभावे को दोषः इति प्रदर्श्यते। प्रेदं ब्रह्म प्रेदं क्षत्रम् इत्यादौ प्रा इत्यस्यापि प्रादयः इति सूत्रेण निपातसंज्ञायाः सद्भावात् प्रगृह्य संज्ञापत्तिः प्रगृह्य संज्ञायां गुणो न स्यादिति। अनन्तरम् एकाचिति एकः अच् यस्य सः इति बहुव्रीहिः नास्ति, किन्तु एकश्चासौ अच्च एकाचिति कर्मधारयः इत्युच्यते। अतः एकाच् पददानेपि प्रेदं ब्रह्म इत्यत्र प्रा इत्यस्य प्रगृह्य संज्ञा कुतो न भवति इति आशंका वारिता। अनन्तरं यदा तत्पुरुषः उच्यते तदा अच् इत्यनेनेव अलम् एकग्रहणं मास्तु। अज्ग्रहणसामर्थ्याच्च अज्रूपः यः निपातः सः प्रगृह्यः स्यादिति अर्थवर्णनं क्रियते। एकग्रहणं व्यर्थं किल इत्युक्तौ एकग्रहणं व्यर्थं सत् ज्ञापकं भवति। अन्यत्र वर्णग्रहणे जातिग्रहणमिति तत्र धिप्सति इति फलमपि उच्यते। अनन्तरम् अनाङ् पदसार्थक्यम् उच्यते। यदि अनाङ् इति न स्यात् तर्हि आ उदकान्तात् वोदकान्तात् इत्यत्रापि आङ्गः प्रगृह्य संज्ञा स्यात्। प्रगृह्य संज्ञायां प्रकृतिभावः स्यात्। आद्गुणः इति गुणो न स्यात् इति। एते विषयाः अस्मिन् पाठ्यांशे प्रधानतः मया विव्रियन्ते। अस्य पाठ्यस्य उपोद्घातः इदानीं मया उच्यते। अस्मिन् पाठ्यांशे शे इति सूत्रस्य विचारः, निपात एकाजनाङ् इति सूत्रस्य च
विचारः वर्तते। तत्र शे इत्यस्य सामान्यतः सिद्धान्तकौमुदीरीत्या अर्थवर्णनं क्रियते। शे इति एकारान्तः यः आदेशः सः प्रगृह्यसंज्ञकः स्यादिति सामान्यतः अर्थः। वस्तुतः तत्र शे इत्यस्मिन् एकार एव शिष्यते, तदन्तस्य प्रगृह्यसंज्ञा इति मया उच्यते। अस्मे इन्द्रा बृहस्पति इत्यत्र अस्मभ्यम् इति अर्थे तत्र भ्यसः शे इत्यादेशे अस्मे इति रूपं भवति। तत्र अस्मे इन्द्रा इत्यत्र अस्मे इत्यस्य अनेन सूत्रेण प्रगृह्यसंज्ञायां यतः शे इति आदेशान्तः अयं शब्दः भवति, अतः प्रगृह्यसंज्ञा अत्र वर्तते इति कृत्वा प्लुतप्रगृह्य अचिनित्यमिति सूत्रेण प्रकृतिभावः भवति, सन्धिकार्यं न भवति। अनन्तरं काशे कुशे वंशे इत्यादावपि काशशब्दात् अथवा कुशशब्दात् वंशशब्दात् वा सप्तम एकवचने ङिप्रत्यये काशा इ इति स्थिते आद्गुणः इति सूत्रेण गुणे काशे इति रूपं भवति। तत्र शे इति शब्दस्वरूपस्य श्रूयमाणत्वात् तस्य प्रगृह्यसंज्ञा कुतो न भवति इत्याशङ्का। अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषया तत्र प्रगृह्यसंज्ञा वार्यते इति समाधानम्। अत्र काशे इत्यत्र काशशब्दे शकारः एवं सप्तमी एकवचनं ङिप्रत्ययः उभौ मिलित्वा शे इति शब्दः निष्पन्नः। अयं शब्दः अनर्थकः इति कृत्वा तस्य शे इति सूत्रे ग्रहणं नास्ति इति कृत्वा प्रगृह्यसंज्ञा न भवति। एवमपि हरिषे बभृषे इत्यादौ कुतः प्रगृह्यसंज्ञा न भवति? अत्र हरिशब्दात् बभृशब्दात् च शप्रत्ययः मत्वर्थीयः, अनन्तरं ङिप्रत्ययः सप्तम्येकवचनम्, अनयोः सन्धिकार्ये कृते शे इति हरिषे इति रूपम्। अत्र शप्रत्ययस्य ङिप्रत्ययस्य च अर्धवत्वेन तयोः समुदायः शे इत्यपि अर्थवान्, अतः अर्थवद्ग्रहणपरिभाषया वारयितुं नैव शक्यते। अतः अत्र प्रगृह्यसंज्ञा कुतो न भवति इत्युक्तौ लक्षणप्रतिपदोक्तपरिभाषया न भवति इति समाधानम्। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया अत्र शे इति शब्दस्य लाक्षणिकत्वेन तस्य शे इति सूत्रे ग्रहणं नास्ति इति कृत्वा तस्य प्रगृह्यसंज्ञा न भवति। वस्तुतः अर्थवद्ग्रहणपरिभाषयैव हरिषे बभुषे इत्यादावपि प्रगृह्यसंज्ञा वारयितुं शक्यते। कुतः इत्युक्तौ यद्यपि हरिषे इत्यत्र शप्रत्ययः अर्थवान् ङिप्रत्ययः अर्थवान्, परन्तु अनयोः समुदायः अनर्थकः। यदा दशदाडिमानि षडपूपाः इत्यादौ अवयवानाम् अर्थवत्वेपि तस्य समुदायस्य पदसमुदायस्य वाक्यस्य अर्थवत्वं नास्ति, तथैव अत्रापि शे इति समुदायः अनर्थकः इति कृत्वा अर्थवद्ग्रहणपरिभाषयैव अत्र प्रगृह्यसंज्ञा वारयितुं शक्यते। अनन्तरं निपात एकाजनाङ् इति सूत्रस्य अर्थः उक्तः। सामान्यतः सिद्धान्तकौमुदीरीत्या मया उच्यते आङ् भिन्नः अज्रूपः यः एकाज्रूपः यः निपातः सः प्रगृह्यः स्यादिति सूत्रार्थः। इ इन्द्रः उ उमेशः इत्युदाहरणम्। एकाज्रूपः निपातः इति उ इति आङ् भिन्नः वर्तते, अतः तस्य प्रगृह्यसंज्ञायां प्लुतप्रगृह्याचनित्यमिति सूत्रेण प्रकृतिभावे सन्धिकार्यं न भवति। इ इन्द्रः उ उमेशः इति रूपं भवति। अनन्तरं निपात इति पदाभावे किं भवति इत्युक्तौ चकारात्र जहारात्र इति प्रत्युदाहरणं दत्तं। चकार इति कृञ् धातोः लिटि प्रथमपुरुष एकवचनान्तं रूपं। तत्र तिपः नलादेशे चकार इति रूपं भवति। नलि यः
अकारः शिष्टः सः एकाज्रूपः अनाङ्गिति कृत्वा तस्य प्रगृह्यसंज्ञा स्यात्। प्रगृह्यसंज्ञायां प्रकृतिभावापत्तिः सवर्णदीर्घो न स्यात्। अतः निपातपदं नलः निपातसंज्ञायाः अभावात् न दोषः। एवम् एकाचिति किमर्थमिति प्रश्नः। प्रेदं ब्रह्म प्रेदं क्षत्रमिति प्रत्युदाहरणं दत्तं भाष्ये। प्रा इदम् इति स्थिते प्रा इत्यस्यापि प्रादयः इति सूत्रेण निपातसंज्ञा वर्तते। अतः आङ् भिन्नः यः निपातः इत्युक्तौ प्रा इति भवति तस्यापि अनेन सूत्रेण निपात एकाजनाङ् इति सूत्रेण प्रगृह्यसंज्ञायां प्रकृतिभावे गुणो न स्यात्, प्रेदम् इति रूपं न स्यात्। अतः एकाच् पदम् एकाच् पदसत्त्वे एकाच्त्वाभावेन न दोषः। अयोः एकाच् इति किमर्थं न भवति? प्रा इत्यपि एकाच् किल इत्युक्तौ अत्रेदं समाधानम्। एकः अच् विशेषः एकाच् इति बहुव्रीहिः नाश्रीयते, किन्तु एकश्चासौ अच्च एकाच् इति कर्मधारयः आश्रीयते। प्रा इत्यस्य एकाज्रूपत्वाभावात् प्रगृह्यसंज्ञापत्तिः नास्ति। यदि तत्पुरुषः आश्रीयते तर्हि एकग्रहणं व्यर्थम्। अच् इत्यनेनैव एकाच् रूपः अजेव यो निपातः इत्यर्थः लभ्यते। पुनः एकग्रहणं किमर्थम् इत्युक्तौ एकग्रहणं व्यर्थं सत् ज्ञापकं भवति अन्यत्र वर्णग्रहणे जातिग्रहणमिति। प्रकृते एकग्रहणसामर्थ्यात् जातिग्रहणं नास्ति इति कृत्वा अज्रूपस्य निपातस्य प्रगृह्यसंज्ञायाम् अच् समुदायस्य आ इ उ अपेहि इत्यत्र आ इ उ इति निपातसमुदायस्य प्रगृह्यसंज्ञा वार्यते। अन्यत्र वर्णग्रहणे जातिग्रहणम् इत्युक्तत्वात् धिप्सति इति रूपसिद्धिः। हलन्ताच्च इति सूत्रेण तत्र सनः कित्वम् इति तत्र तद्विषयवर्णनसन्दर्भे मया विवरणरूपतया उच्यते। एवम् अनाङ्पदं किमर्थमिति शङ्का वर्तते। आ उदकान्तात् ओदकान्तात् इति प्रत्युदाहरणम्। अत्र अनाङ्गिति पदाभावे एकः अज्रूपः अथवा एकाज्रूपः यः निपातः इत्युक्तौ आ इति वर्तते तस्यापि प्रगृह्यसंज्ञा स्यात्। प्रगृह्यसंज्ञायां प्रकृतिभावः स्यात्, प्रकृतिभावे सन्धिकार्यं न स्यात्। अतः अनाङ्गिति पदम् अनाङ्गिति पदसद्भावे च आङ्गः प्रगृह्यसंज्ञायाः प्रतिषेधः वर्तते इति कृत्वा अत्र प्रगृह्यसंज्ञा न भवति। प्रगृह्यसंज्ञायाः भावे प्रकृतिभावः न भवति, सन्धिकार्यं भवति। आद्गुणः इति गुणे ओदकान्तात् इति रूपं सिद्ध्यति इति अयम् उपोद्घातः भवतां सौकर्याय मया उक्तः। प्रथमतः शे इति सूत्रस्य सिद्धान्तकौमुद्यानुसारेण अर्थः मया विव्रियते। शे इति एकपदं सूत्रमिदं ईदुदेद्योजनं प्रगृह्यमिति प्रगृह्यमित्यनुवर्तते। शे इति एकारान्तः आदेशः प्रगृह्यसंज्ञकः स्यादिति सूत्रस्य अर्थः। सुपां सुलुक् इत्यादि सूत्रेण सुपां शे इत्यादेशः विहितः। सः आदेशः यस्य शब्दस्य अन्ते वर्तते तस्य शब्दस्य शे इत्यादेशान्तस्य प्रगृह्यसंज्ञा वर्तते। अस्मे इन्द्रा बृहस्पति इत्युदाहरणम्। अस्मच्छब्दात् भ्यस् प्रत्यये अस्मद्भ्यस् इति स्थिते शे इति सूत्रेण प्रगृह्यसंज्ञा वक्तव्या, परन्तु ततः प्राक् अस्मद्भ्यस् इति स्थिते सुपां सुलुक् इत्यादि सूत्रेण भ्यसः शे इत्यादेशे अस्मद् शे इति स्थिते शकारस्य लषक्वतद्धिते इति सूत्रेण संज्ञायां लोपे अस्मद् ये इति जाते शेषे लोपः इति सूत्रेण अद्दित्यस्य लोपे अस्म ये अस्मे इति रूपं भवति। अत्र निपात एकाजनाङ् इति सूत्रेण
प्रगृह्यसंज्ञा न भवति। अतः अनेन सूत्रेण शे इति सूत्रेण प्रगृह्यसंज्ञा विहिता। वस्तुतः छन्दस्येव अयं प्रयोगः वर्तते, तथापि अवग्रहे अस्मे इति त्वे इति अवग्रहे प्रयोगः लौकिकः अपि वर्तते इति कृत्वा सूत्रमिदम् अत्र उपन्यस्तम्। एवञ्च अस्मे इति शे इति एकारान्तस्य आदेशस्य अत्र सद्भावात् अनेन सूत्रेण प्रगृह्यसंज्ञायां प्लुतप्रगृह्य अचिनित्यमिति सूत्रेण प्रकृतिभावे सन्धिकार्यं न भवति। अस्मे इन्द्रा बृहस्पति इति रूपं सिद्ध्यति। अस्मे इन्द्रा बृहस्पति इत्यत्र ईदुदे द्विवचनं प्रगृह्यमिति सूत्रेण एदन्तत्वात् प्रगृह्यसंज्ञा कुतो न भवति इत्युक्तौ द्विवचनत्वाभावात् न भवति इति समाधानम्। एवं निपात एका जनाङ्गिति एकस्त्वन्नास्ति निपात्तत्वन्नास्ति, अतः तेन सूत्रेणापि प्रगृह्यसंज्ञा वक्तुं नैव शक्यते। अतः पृथक् शे इति सूत्रम् आरब्धम्। शे इति सूत्रेण प्रगृह्यसंज्ञायाम् अस्मे इन्द्रा इत्यादौ प्रकृतिभावे सन्धिकार्यं न भवति। इदानीं काचन आशंका क्रियते। काशे कुशे वंशे इत्यादौ काशशब्दात् सप्तम्येकवचने काशा इति स्थिते आद्गुणः इति सूत्रेण गुणे काशे इति रूपं भवति। अत्र शे इति शब्दस्वरूपस्य श्रूयमाणत्वात् अस्य प्रगृह्यसंज्ञा कुतो न भवति इत्याशंका वर्तते। अत्रेदं वार्तिकं शेऽर्थवद्ग्रहणात् शेऽर्थवद्ग्रहणात् इति वार्तिकम्। शेश्चासौ अर्धवांश्च शेऽर्धवान्, शेऽर्धवतः ग्रहणं शेऽर्धवद्ग्रहणं, तस्मात् शेऽर्धवद्ग्रहणात् इति। अर्धवतः शे इत्यस्यैव ग्रहणात् काशे कुशे वंशे इत्यादौ प्रगृह्यसंज्ञा न भवति। यतः काशशब्दे शकारः सप्तम्येकवचनम् इकारः, अनयोः सन्धौ शे शब्दः निष्पन्नः अयम् अनर्थकः। अतः शे इति सूत्रे अर्धवतः शे शब्दस्वरूपस्यैव ग्रहणात् अस्य शे शब्दस्वरूपस्य निरर्थकत्वात् अस्य ग्रहणाभावात् प्रगृह्यसंज्ञा न भवति इति समाधानम्। काशे कुशे वंशे इत्यादौ शे इति सूत्रेण प्रगृह्यसंज्ञा अर्धवद्ग्रहणपरिभाषया वारिता, परन्तु हरिषे बभृषे इत्यादौ प्रगृह्यसंज्ञा शे इति सूत्रेण कुतो न भवति इति इदानीम् आशंका क्रियते। तत्र हरिशब्दात् बभ्रुशब्दाच्च लोमादि पामादि पिच्छादिभ्यः शनेलचः इति सूत्रेण मत्वर्थेयः शप्रत्ययः हरिष इति जाते। तदन्तात् सप्तम्येकवचने ङिप्रत्यये हरिषा इति स्थिते आद्गुणः इति सूत्रेण गुणे हरिषे इति रूपम्, एवं बभ्रुषे इति रूपम्। तत्र मत्वर्धीयेन शप्रत्ययः अर्धवान्, एवं अधिकरणवाचकत्वेन सप्तम्येकवचनमपि अर्धवत्। अनयोः सन्धौ शे इति शब्दः निष्पन्नः। द्वयोः अवयवयोः अर्धवत्वेन समुदायः शे इत्यपि अर्धवान्। एवञ्च अर्धवतः शे शब्दस्य सद्भावात् अत्र शे इत्यस्य शे इति सूत्रेण प्रगृह्यसंज्ञा कुतो न भवति इति प्रश्नः वर्तते। तत्रेदं समाधानं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति। यः लाक्षणिकः शब्दः यः प्रतिपदोक्तः शब्दः उभौ एकत्र वर्तेते, तत्र तयोः मध्ये कस्य ग्रहणम् इत्युक्तौ प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषायाः अर्थः। लक्षणेन निष्पन्नः लाक्षणिकः इति कृत्वा
तत्र लक्षणप्रतिसन्धानद्वारेण लाक्षणिकस्य प्रतिपत्तिः भवति इति कृत्वा प्रतिपत्तेः विलम्बः, प्रतिपदोक्तस्य तु साक्षात् प्रतिपत्तिः भवति इति कृत्वा प्रतिपत्तिः वेगेन भवति, झटिति भवति। अतः इदमेव मूलं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणे इदमेव बीजम् इत्यपि उच्यते परिभाषायाम्। एवञ्च हरिषे बभृषे इत्यादौ शे इत्यस्य हरिषा इति स्थिते आद्गुणः इति सूत्रेण गुणेन निष्पन्नत्वात् स्वभाव सिद्धत्वाभावात् अस्य शे इति सूत्रेण प्रगृह्य संज्ञा न भवति। शे इति प्रगृह्य संज्ञा विधायक सूत्रे प्रतिपदोक्तस्यैव शे इत्यस्य ग्रहणात् अस्मभ्यम् इत्यादौ अस्मद्भ्यस् इति स्थिते भ्यसः सुपां सुलुकित् सूत्रेण शे आदेशः विहितः अस्मे इति रूपं निष्पन्नं, तत्र शे इति प्रतिपदोक्तः, अतः तस्यैव ग्रहणं न तु लाक्षणिकस्य हरिषे इत्यादि शब्दगतस्य शे इत्यस्य। वस्तुतः अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषयैव अत्र दोषवारणं कर्तुं शक्यते। यतः हरिषशब्दे शशब्दः मत्वर्थीयेन अर्थवान् एवं इप्रत्ययः अधिकरणवाचकत्वेन अर्थवान्, परन्तु तयोः समुदायस्तु अनर्थकः। यथा दशदाडिमादि वाक्यसमुदाये अवयवानाम् अर्थवत्वेपि समुदायस्य यथा अनर्थकत्वम् एवमेव अवयवयोः अर्थवत्वेपि समुदायस्य अनर्थकत्वम्। अपि च अन्यः विशेषः वर्तते, तत्र सप्तमी विभक्तिः हरिष शब्दार्थगत संख्याद्योतनाय एवं तद्गत अधिकरण शक्ति द्योतनाय च इयं विभक्तिः प्रवृत्ता, न तु केवल शशब्दार्थगत शक्त्यादि बोधनाय। एवञ्च शे इत्यस्य अनर्थकत्वेन तस्य शे इति प्रगृह्य संज्ञा विधायक सूत्रे अग्रहणात् हरिषे बभृषे इत्यादौ अर्थवद्ग्रहणेन अनर्थकस्य इति परिभाषयैव प्रगृह्य संज्ञा वारयितुं शक्यते। लक्षणप्रतिपदोक्तपरिभाषया वारणं नावश्यकम्। इदानीं निपात एकाजनाङ्ग इति सूत्रमधिकृत्य मया अध्याप्यते। निपातः एकाच् अनाङ् इति पदच्छेदः, ईदुदेद्विवचनं प्रगृह्यम् इति सूत्रात् प्रगृह्यम् इत्यनुवर्तते। अस्मिन् सूत्रे निपातः इति पुंलिङ्गे वर्तते इति कृत्वा प्रगृह्यम् इत्यपि प्रगृह्यः इति पुंलिङ्गतया विपरिणम्यते। एवञ्च एकोच् निपातः आङ् भिन्नः प्रगृह्य संज्ञकः स्यादिति सूत्रस्य अर्थः। इ इन्द्रः उ उमेशः इत्युदाहरणम्। इ विस्मये उ वितर्के इत्युक्तम्। विस्मयार्थे इ इति निपातः, वितर्कार्थे उ इति निपातः। अत्र एकः अच् इत्युक्तौ इ इति वर्तते, सः आङ्भिन्नः भवति निपातः इति कृत्वा चादयो सत्वे इति सूत्रेण निपातसंज्ञा अत्र वर्तते। एवञ्च एकोच् आङ्वर्जः निपातः इ इति उ इति अनयोः निपात एकाजनाङ् इति सूत्रेण प्रगृह्य संज्ञायां पुलतप्रगृह्या अचिनित्यमिति सूत्रेण प्रकृतिभावे सन्धिकार्यं न भवति, प्रकृतस्थले सवर्णदीर्घो न भवति। अस्मिन् सूत्रे निपातपदसार्थक्यम् इदानीम् अस्माभिः आलोच्यते।
निपातः इति किमर्थम् इति एकाजनाङ् इति सूत्रेणैव भवतु निपात इति पदं मास्तु इति। तदानीं सूत्रस्य अयमर्थः भवति एको अच् आङ्वर्जः निपातसंज्ञकः स्यादिति। तदानीं को दोषः इत्युक्तौ चकारात्र जहारात्र इत्यपि प्रगृह्य संज्ञा स्यात्। तथा हि कृञ् धातोः लिटि प्रथमपुरुषैकवचने परस्मैपद तिप्रत्यये कृ ति इति स्थिते तिपः परस्मैपदानां नलतुसुस्थलथुसणल्वमाः इति सूत्रेण नलादेशे कृ आ इति स्थिते लिटिधातोरनभ्यासस्य इति सूत्रेण धातोः द्वित्वे कृ कृ आ इति जाते वरदत्वे रपरत्वे कुहोश्चुः इति सूत्रेण अभ्यासगत ककारस्य चुत्वे चक्रु आ इति जाते अचोयणिति इति सूत्रेण वृद्धौ चकारा इति रूपम्। एवं ह्रूहरणे इति धातोः लिटि प्रथमपुरुषैकवचने जहारा इति रूपम्। इदानीं चकार अत्र इत्यवस्थायाम् एको अच् आङ् भिन्नः इत्युक्तौ नल् प्रत्ययगतः अकारोऽपि भवति। एवञ्च चकार इत्यत्र नलः अकारस्यापि एकाजनाङ् इति अनेन सूत्रेण प्रगृह्य संज्ञायां प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण प्रकृतिभावे चकार अत्र इति रूपेण भाव्यं सवर्णदीर्घेण न भाव्यं चकारात्र इति रूपं न स्यात्। एवं जहारात्र इति रूपं न स्यात्। निपात इति पदसत्वे च अत्र नलः अकारस्य निपातसंज्ञायाः अभावात् न प्रगृह्य संज्ञा इति। अत्र प्रश्नोत्तरयोः आशयः उद्योते एवं वर्णितः। एकः अच् एकाज्रूपः निपात एव अर्थवान् प्रत्ययेषु एकः अच् अर्थवान् नास्ति। अतः निपात इति पदाभावेपि प्रत्ययानां प्राप्तिर्नास्ति इति प्रष्टुः आशयः। समाधानं तु प्रत्ययानामपि अर्थवत्वमस्ति। तिबादिना कर्त्राद्यर्थप्रतीतिः अस्ति। तिबादिसत्वे कर्त्राद्यर्थप्रतीतिः तिबाद्यभावे कर्त्राद्यर्थप्रतीतिः नास्ति इति अन्वयव्यतिरेको अत्रापि वर्तेते। एवञ्च प्रत्ययस्यापि अर्थवत्वात् आङ्वर्जः एकोच् इत्युक्तौ नल्गतः अकारोऽपि भवति। अतः तस्यापि प्रगृह्यसंज्ञा प्राप्नोति। तद्वारणार्थं निपात इति पदम् इति समाधानस्य आशयः। एवं रीत्या प्रश्नोत्तरयोः आशयः मया उद्योतरीत्या उक्तः। निपात एकाजनाङ् इति सूत्रे एकाच् पदस्य सार्थक्यम् इदानीं वर्ण्यते। यदि एकाच् पदं नास्ति तर्हि प्रेदं ब्रह्म प्रेदं क्षत्रम् इत्यादावपि प्रगृह्यसंज्ञा प्राप्नोति। प्रा इदम् इति स्थिते प्रा इत्यस्य प्रादयः इति सूत्रेण निपातसंज्ञा उक्ता। अतः आङ्वर्जः निपातः इत्युक्तौ प्रा इति भवति। अतः प्रा इत्यस्य प्रगृह्यसंज्ञायां प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण प्रकृतिभावे सन्धिकार्यं न स्यात्। आद्गुणः इति गुणो न स्यात्। अतस्तद्वारणाय एकाच् पदं दत्तम्। एकाच् पददाने च अस्य एकास्त्वाभावात् प्रगृह्यसंज्ञा न भवति। अतः न दोषः। अयि भोः एकाच् पदसत्वेपि कुतः प्रगृह्यसंज्ञा न भवति?
प्रा इत्यस्यापि एकास्त्वं वर्तते किल इत्युक्तौ नाम प्रष्टुः अयम् आशयः अजन्तत्वं वर्तते अज्विशिष्टत्वं वर्तते इति प्रष्टुः आशयः। तत्र समाधानम् इदमुच्यते एकाचिति नायं बहुव्रीहिः। एकः अच् एसेसः एकाचिति नैव उच्यते, किन्तु एकश्चासौ अच्च एकाचिति तत्पुरुषः समानाधिकरणः उच्यते, नाम कर्मधारयः। एकश्चासौ अच्च इत्युक्तौ एकाज्रूपः यः निपातः सः प्रगृह्यसंज्ञकः स्यादिति अर्थः। प्रा इत्यस्य एकाज्रूपत्वाभावात् अत्र प्रगृह्यसंज्ञा न भवति। प्रगृह्यसंज्ञायाः अभावे प्लुतप्रगृह्या अचिनित्यमिति सूत्रेण प्रकृतिभावोऽपि न भवति, न कोऽपि दोषः। निपात एकाजनाङ्गिति अस्मिन् सूत्रे एकाच् पदस्य कर्मधारयसमासः उक्तः, एकश्चासौ अच्च एकाच् इति। यदि कर्मधारयसमासः उच्यते तर्हि एकग्रहणं व्यर्थम् इति इदानीं पूर्वपक्षः क्रियते। निपातो जनाङ् इत्येव सूत्रमस्तु, एकग्रहणं मास्तु इति पूर्वपक्षः क्रियते। तर्हि मध्ये अवान्तरपूर्वपक्षः अस्ति, अयिभोः एकपदस्य अभावे प्रेदं ब्रह्म इत्यादौ अजन्तस्य प्रा इत्यस्य प्रगृह्यसंज्ञा कुतो न भवति इति। इदं समाधानम् अज्ग्रहणसामर्थ्यादेव अजेवयो निपातः इति व्याख्यायते। यदि अच्च अन्यच्च तत्र स्यात् तर्हि अचिति किमर्थम्? अज्ग्रहणाभावेपि सः अर्थः लभ्यते। एवञ्च अज्ग्रहणसामर्थ्यात् अजेवयो निपातः इत्यर्थः वर्ण्यते। अजन्तः यः निपातः इति न व्याख्यायते। एवञ्च प्रेदं ब्रह्म इत्यत्र प्रा इत्यस्य अज्रूपत्वाभावात् प्रगृह्यसंज्ञा वार्यते। पुनः अन्यः अवान्तरपूर्वपक्षः अस्ति, अयिभोः तत्र अच्पदाभावे अज्ग्रहणसामर्थ्यादिति किल भवद्भिरुच्यते, अज्ग्रहणाभावे हलन्तस्य प्रगृह्यसंज्ञा कुतो न भवति? पुरोहिः इत्यादौ पुरस् अहिः इति स्थिते ऋत्वे पुरर् अहिः इति जाते हलन्तस्य रान्तस्यापि प्रगृह्यसंज्ञायाम् अतोरोरपुल्दादपुल्ते इति उत्वं कथं भवति? हलन्तस्य प्रगृह्यसंज्ञापत्तिः इत्युक्तौ तत्र भाष्यकाराणाम् इदं समाधानं नैव दोषो न प्रयोजनमिति। अर्थात् भाष्यकाराणाम् अयम् आशयः पुरोहिः इत्यपि प्रयोजनं नास्ति इति। अज्ग्रहणाभावेपि तत्र न कोऽपि दोषः इति। कथमित्युक्तौ पुरर् अहिः इति स्थिते प्रगृह्यसंज्ञायां कर्तव्यायां सस्जुषोरुः इति ऋत्वम् असिद्धमिति कृत्वा रान्तस्य प्रगृह्यसंज्ञैव न प्रवर्तते। अयिभोः पुरस् इत्यस्य प्रगृह्यसंज्ञाया वर्तते, सा एकदेशविकृतन्यायेन पुरर् इत्यत्रापि वर्तते। दोषः अस्ति किल इत्युक्तौ भोः प्रगृह्यसंज्ञा अस्तु नाम प्रकृतिभावे कर्तव्ये, तस्य रान्तस्य प्रकृतिभावे कर्तव्ये ऋत्वस्य असिद्धत्वात् प्रकृतिभावः न भवति। एवञ्च अर्थात् प्रगृह्यसंज्ञायां प्रकृतिभावे च ऋत्वस्य असिद्धत्वात् रान्तस्य प्रगृह्यसंज्ञा नास्ति, प्रकृतिभावः नास्ति। अतः पुरोहिः इत्यादौ हलन्तस्य प्रगृह्यसंज्ञावारणार्थं निपात एकाजनाङ् इत्यत्र एकाचित्यत्र अज्ग्रहणम् आवश्यकमिति नैव वक्तव्यम्। एवञ्च अज्ग्रहणसामर्थ्यात् अजेवयो निपातः इत्यर्थः लभ्यते। तेनैव प्रेदं ब्रह्म इत्यादौ प्रगृह्यसंज्ञावारणे एकग्रहणं व्यर्थम् इति पूर्वपक्षः।
एतावत्पर्यन्तं किमुक्तम्? एकग्रहणं व्यर्थमिति उक्तम्। अज्ग्रहणसामर्थ्यादेव अजेवयो निपातः इत्यर्थः कल्प्यते। एवञ्च प्रेदं ब्रह्म प्रेदं क्षत्रम् इत्यादौ न दोषः इति उक्तम्। अत्र इदं पृच्छ्यते, अयि भोः, आद्यन्तवदेकस्मिन् इति एका परिभाषा, येन विधिस्तदन्तस्य इति एका परिभाषा, अनयोः परिभाषयोः कुत्रचित् सावकाशयोः प्रकृते नाम निपात एकाजनाङ् इति सूत्रे आद्यन्तवदेकस्मिन् इति परिभाषा एव प्रवर्तते, न तु येन विधिस्तदन्तस्य इत्यत्र किं विनिगमनम् इति अयमाशयः। येन विधिस्तदन्तस्य इति सूत्रस्य ओरावश्यके इति सूत्रे चारितार्थ्यं वर्तते, लाव्यं पाव्यम् इति। तत्र ओरावश्यके इति सूत्रे धातोः इत्यधिकारः वर्तते। धातोः इति विशेष्यं, तस्य ओः इति विशेषणं, विशेषणत्वात् येन विधिस्तदन्तस्य इति तदन्तविधिः, उवर्णान्तः यः धातुः तस्मादित्यर्थः लभ्यते। तत्र धातोः इति विशेष्यत्वमेव न तु विशेषणत्वमिति। उकारः यः धातुः इति अर्थः नास्ति तस्य असम्भवात्। यद्यपि उङ् इत्यस्ति तथापि उङ् इति धातुरस्ति, तथापि अनभिधानात् तस्मात् ण्यत्प्रत्ययः न भवति। एवञ्च धातोः इति अधिकारे धातुः विशेषरूपतयैव स्वीक्रियते, न तु विशेषणरूपतया। एवञ्च येन विधिस्तदन्तस्य इति सूत्रं तत्र चरितार्थम्। आद्यन्तवदेकस्मिन् इति सूत्रञ्च मिदचोन्त्यात्परः इति सूत्रे चरितार्थम्। तत्र अन्त्यपदस्य श्रूयमाणत्वात् आद्यन्तवदेकस्मिन् इति सूत्रं प्रवर्तते इति सहजतया ज्ञायते। एवञ्च अनयोः द्वयोः परिभाषयोः सावकाशत्वे निपात एकाजनाङ् इति सूत्रे इदानीम् एकपदं नास्ति इति यदि भाव्यते तर्हि निपातो जनाङ् इति सूत्रे कुतः आद्यन्तवदेकस्मिन् इति परिभाषा एव प्रवर्तते, न तु येन विधिस्तदन्तस्य इति परिभाषा इत्यत्र किं विनिगमनम्? अर्थात् यदि निपातः विशेष्यः स्यात्, तस्य अचिति विशेषणं स्यात्, तर्हि अजन्तो निपातः इत्यर्थः लभ्येत। परन्तु येन विधिस्तदन्तस्य इति परिभाषायाः प्रवृत्तिः न क्रियते, किन्तु आद्यन्तवदेकस्मिन् इति परिभाषायाः प्रवृत्तिः क्रियते। अर्थात् निपातः इति विशेषणमेव अजेवयो निपातः इत्यर्थः। एवं रीत्या अजेवयो निपातः इति अर्धलाभार्थम् आद्यन्तवदेकस्मिन् इति परिभाषा एव अत्र प्रवर्तते इति कथं वक्तव्यम्? अजन्तो यो निपातः इति अर्धसिद्धिः येन विधिस्तदन्तस्य इति सूत्रेण भवति, तत्सूत्रम् अत्र न प्रवर्तते इति कथं वक्तव्यम्? अजेवयो निपातः इति अर्धलाभार्थम् आद्यन्तवदेकस्मिन् इति परिभाषा एव अत्र प्रवर्तते इति कथं सिद्ध्यति इत्युक्तौ अनाङ् इति प्रतिषेधसामर्थ्यादेव इदं ज्ञायते। आद्यन्तवदेकस्मिन् इति परिभाषा एव प्रवर्तते, न तु येन विधिस्तदन्तस्य इति। यदि येन विधिस्तदन्तस्य इति परिभाषा प्रवर्तेत तर्हि अजन्तो यो निपातः इत्यर्थः लभ्येत। तत्रापि मुख्याजन्तस्य एव ग्रहणात् आङ्गः आकारस्य मुख्याजन्तत्वाभावात् प्रगृह्यसंज्ञायाः प्राप्तेरेव अभावे तत्र प्रगृह्यसंज्ञावारणार्थं कृतम् अनाङ् इति विशेषणं व्यर्थं स्यात्। अतः अनाङ् इति प्रतिषेधसामर्थ्यात् अत्र येन विधिस्तदन्तस्य इति सूत्रं न प्रवर्तते, किन्तु आद्यन्तवदेकस्मिन् इति सूत्रमेव प्रवर्तते इति ज्ञायते। एवञ्च अज्ग्रहणसामर्थ्यात् अजेवयो निपातः इत्यर्थः विज्ञायते।
एवञ्च प्रेदं ब्रह्म प्रेदं क्षत्रमित्यादौ अज्रूपस्य निपातस्य अभावात् प्रगृह्यसंज्ञायाः अप्राप्तौ तत्र प्रगृह्यसंज्ञावारणार्थमपि एकग्रहणम् आवश्यकमिति नैव वक्तव्यम्। अतः एकग्रहणं व्यर्थमेव इति पूर्वपक्षः। एवञ्च अज्ग्रहणेनैव सिद्धे एकग्रहणं व्यर्थं स तु ज्ञापयति। अन्यत्र वर्णग्रहणे जातिग्रहणं भवति इति। यदि एकः वर्णः यदि गृह्यते चेत् तत्र वर्णत्वजातिविशिष्टस्य ग्रहणमपि भवति। प्रकृतसूत्रे तादृशजातिग्रहणाभावाय एकग्रहणम् आवश्यकम्। अन्यथा किं भवति? आ ई उ अपेहि इत्यादौ आ ई उ इति निपातसमुदायस्य प्रगृह्यसंज्ञा स्यात्। तदानीं उ इत्यस्य प्रकृतिभावे यणादेशः न भवति, परन्तु पूर्वनिपातयोः आ ई इत्यनयोः प्रगृह्यसंज्ञा न स्यात्, प्रकृतिभावः न स्यात्। अतः निपातो जनाङ् इत्युक्तौ अचः प्रगृह्यसंज्ञायाम् अच्त्वविशिष्ट समुदायस्यापि ग्रहणापत्तौ तद्वारणाय एकग्रहणं चरितार्थम्। अस्य ज्ञापनस्य फलं धिप्सति इत्यत्र हलन्ताच्च इति सनः कित्वसिद्धिः। तत्र दम्भधातोः सनि दम्भ इच्छा इति सूत्रेण इत्वे धातोः द्वित्वे अत्र लोपोऽभ्यासस्य इति धातोः लोपे दिम्भसा इति जाते हलन्ताच्च इति सूत्रेण इक्समीपाद्धलः परः जलादिः सन् कित् स्यादित्युच्यते। दिम्भधातोः इकारः इक् वर्तते, परन्तु तस्य समीपे केवलं नकारः अस्ति, तस्मात् परः सन् नास्ति। भकारात् परः सन् अस्ति, परन्तु इक् समीपः न भवति सः। अतः अत्र किमुच्यते अस्माभिः वर्णग्रहणे जातिग्रहणमिति। हल्त्वजातिविशिष्टवर्णद्वयम् इक् समीपे वर्तते इति स्वीकृत्य तस्मात् परः झलादिः सन् कित् भवति इत्युक्त्वा अनिदितां हलोपदायाः किङ्ति सूत्रेण उपधाभूतस्य नकारस्य लोपः अस्माभिः उक्तः धिप्सति इति रूपं सिद्धम्। एवञ्च एकग्रहणस्य इदं ज्ञापनं भवति, अन्यत्र वर्णग्रहणे जातिग्रहणं भवति इति। निपात एकाजनाङ् इति सूत्रे अनाङ् पदाभावे निपात एकाच् इत्येव सूत्रकरणे आ उदकान्तात् ओदकान्तात् इत्यत्रापि आङ्गः आकारस्य प्रगृह्यसंज्ञा स्यात्। एकोच निपातः इत्युक्तौ आ इति भवति, तस्यापि प्रगृह्यसंज्ञायां प्रकृतिभावे सन्धिकार्यं न स्यात्। अनाङ्पददाने च अयम् आङ् भवति, तस्य प्रगृह्यसंज्ञा न भवति। आ एवं नु मन्यसे आ एवं किल ततु इत्यादौ अत्र आकारः निरनुबन्धकः आङ् इति न भवति। अतः आङ् भिन्नः वर्तते इति कृत्वा अत्र प्रगृह्यसंज्ञा प्रवर्तते एव। क्व पुनरयम् आकारः सानुबन्धकः क्व निरनुबन्धकः इत्यत्र एषा कारिका वर्तते। ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातं ङितं विद्यात् वाक्यस्मरणयोरङित् इति। एवं रीत्या निपात एकाजनाङ् इति सूत्रं सम्पूर्णरूपेण मया अध्यापितम्।